दशकम् 85 जरासन्ध शिशुबालवधः योगमायै रागम्। ततो मगधभूभृता चिरनिरोधसंक्लेशितं ततो मगधभूभृता चिरनिरोधसंक्लेशितं शताष्टकयुधायुत द्वितयमीश भूमिभृतां शताष्टकयुधायुत द्वितयमीश भूमिभृताम् अनाथशरणायते कमपि पूरुषं प्राहिणोत् अनाथशरणायते कमपि पूरुषं प्राहिणोत् अयाचत समागद क्षपणमेव किं भूयसा अयाचत समागद क्षपणमेव किं भूयसा ततो मगधभूभृता चिरनिरोधसंक्लेशितं सदाष्टकयुधायुत द्वितयमीश भूमिभृताम् अनाथशरणायते कमपि पूरुषं प्रागिणोत् अयाचत समागद क्षपणमेव किं भूयसा इयासुरभिमागधं तदनु नारदोऽधीरिदात् इयासुरभिमागधं तदनु नारदोऽधीरिदात् युधिष्ठिरमघोद्यमात् उभयकार्यपर्याकुलो युधिष्ठिरमुखोद्यमात् उभयकार्यपर्याकुलः विरुद्धजैनोद्भरात् उभयसिद्धिरित्युद्धवे विरुद्धजैनोद्भरात् उभयसिद्धिरित्युद्धवे शशंसुषि निजैः समं पुरमियेत यौधिष्ठिरीं शशंसुषि निजैः समं पुरमियेत यौधिष्ठिरीम् इयासुरभिमागधं तदनु नारदोऽधीरिदात् युधिष्ठिरमघोद्यमात् उभयकार्यपर्याकुलो विरुद्धजैनोद्भरात् उभयसिद्धिरित्युद्धवे शशंसुषि निजैः समं पुरमियेत यौधिष्ठिरी अशेषदयितायुते त्वयि समागते धर्मजो अशेषदयितायुते त्वयि समागते धर्मजो विजित्य सहजैर्महीं भवदपाङ्गसंवर्धितैः विजित्य सहजैर्महीं भवदपाङ्गसंवर्धितैः श्रियं निरुपमां वहन् अहभक्तदासायितं श्रियं निरुपमां वहन् अहभक्तदासायितं भवन्तमयिमागते प्रहितवान् स भीमार्जुनं भवन्तमयिमागधे प्रहितवान् स भीमार्जुनम् अशेषदयितायुते त्वयि समागते धर्मजो विजित्य सहजैर्महीं भवदपाङ्गसंवर्धितैः श्रियं निरुपमां वहन् अहभक्तदासायितं भवन्तमयिमागधे प्रहितवान् स भीमार्जुनम् गिरिव्रजपुरं गतास्तदनु देवयूयं त्रयो गिरिव्रजपुरं गतास्तदनु देवयूयं त्रयो यया च समरोत्सवं द्विजमिषेण तं मागधं यया च समरोत्सवं द्विजमिषेण तं मागधम् अपूर्णसुकृतं त्वमुं पवनजेन सङ्ग्रामयन् अपूर्णसुकृतं त्वमुं पवनजेन सङ्ग्रामयन् निरीक्ष्य सहजिष्णुना त्वमपि राजयुध्वा स्थितः निरीक्ष्य सहजिष्णुना त्वमपि राजयुध्वा स्थितः गिरिव्रजपुरं गतास्तदनु देवयूयं त्रयो यया च समरोत्सवं द्विजमिषेण तं मागधम् अपूर्णसुकृतं त्वमुं पवनजेन सङ्ग्रामयन् निरीक्ष्य सहजिष्णुना त्वमपि राजयुध्वा स्थितो अशान्तसमरोद्धतं विटपपाटना संज्ञया अशान्तसमरोद्धतं विटपपाटना संज्ञया निपात्य जरसस्सुतं पवनजेन निष्पाटितं निपात्य जरसस्सुतं पवनजेन निष्पाटितं विमुच्य नृपतीन्मुदा समनुगृह्य भक्तिं परां विमुच्य नृपतीन्मुदा समनुगृह्य भक्तिं परां दिदेशितगतस्पृहान् अपि च धर्मगुप्तिः भुवः दिदेशितगतस्पृहान् अपि च धर्मगुप्त्यै भुवः
अशान्तसमरोद्धतं विटपपाटनासंज्ञया निपात्य जरसस्सुतं पवनजेन निष्पाटितं विमुच्य नृपतीन्मुदा समनुगृह्य भक्तिं परां दिदेशितगतस्पृहान् अपि च धर्मगुप्त्यै भुवः प्रचकृषि युधिष्ठिरे तदनुराजसूयाध्वरं प्रचकृषि युधिष्ठिरे तदनुराजसूयाध्वरं प्रसन्नभृतगीभवत् सकलराजकव्याकुलं प्रसन्नभृतगीभवत् सकलराजकव्याकुलं त्वमप्यै जगत्पते द्विजपदावनेजाधिकं त्वमप्यै जगत्पते द्विजपदावनेजाधिकं चकर्त किमु कथ्यते नृपवरस्य भाग्योन्नतिः चकर्त किमु कथ्यते नृपवरस्य भाग्योन्नतिः प्रचकृषि युधिष्ठिरे तदनुराजसूयाध्वरं प्रसन्नभृतगीभवत् सकलराजकव्याकुलं त्वमप्यपि जगत्पते द्विजपदावनेजाधिकं चकर्त किमु कथ्यते नृपवरस्य भाग्योन्नतिः ततः सवनकर्मणि प्रवरमग्र्यपूजाविधिं ततः सवनकर्मणि प्रवरमग्र्यपूजाविधिं विचार्य सह देववागनुगतः स धर्मात्मजो विचार्य सह देववागनुगतः स धर्मात्मजो व्यदत्त भवते मुदा सदसि विश्वभूतात्मने व्यदत्त भवते मुदा सदसि विश्वभूतात्मने तदा ससुरमानुषं भुवनमेव तृप्तिं दधौ तदा ससुरमानुषं भुवनमेव तृप्तिं दधौ ततः सवनकर्मणि प्रवरमग्र्यपूजाविधिं विचार्य सह देववागनुगतः स धर्मात्मजो व्यदत्त भवते मुदा सदसि विश्वभूतात्मने तदा ससुरमानुषं भुवनमेव तृप्तिं ददौ ततः सपदि चेदिपो मुनिनृपेषु तिष्ठत्स्वहो ततः सपदि चेदिपो मुनिनृपेषु तिष्ठत्स्वहो सभाजयति को जटः पशुपदुर्दुरूटं वटुं सभाजयति को जटः पशुपदुर्दुरूटं वटुम् इति त्वयि स दुर्वचो विततिमुद्वमन्नासनात् इति त्वयि स दुर्वचो विततिमुद्वमन्नासनात् उदापतदुधायुतो समपतन्नमुं पाण्डवाः उदापतदुधायुतः समपतन्नमुं पाण्डवाः ततः सपदि चेदिपो मुनिनृपेषु तिष्ठत्स्वहो सभाजयति को जटः पशुपदुर्दुरूटं वटुम् इति त्वयि स दुर्वचो विततिमुद्वमन्नासनात् उदापतदुधायुधोः समपदन्नमुं पाण्डवाः निवार्य निजपक्षगान् अभिमुखस्य विद्वेषिणो निवार्य निजपक्षगान् अभिमुखस्य विद्वेषिणो त्वमेव जगृषे शिरो धनुजधारिणा स्वारिणा त्वमेव जगृषे शिरो धनुजधारिणा स्वारिणा जनुस्त्रितयलब्धया सततचिन्तया शुद्धदी जनुस्त्रितयलब्धया सततचिन्तया शुद्धदीः त्वया सपरमेकताम् अधृतयोगिनां दुर्लभां त्वया सपरमेकताम् अधृतयोगिनां दुर्लभां निवार्य निजपक्षगान् अभिमुखस्य विद्वेषिणो त्वमेव जगृषे शिरो धनुजधारिणा स्वारिणा जनुस्त्रिदयलब्धया सततचिन्तया शुद्धदीः त्वया सपरमेकताम् अधृतयोगिनां दुर्लभाम् ततः सुमहिते त्वया क्रतुवरे निरूढे जनो ततः सुमहिते त्वया क्रतुवरे निरूढे जनो ययौ जयति धर्मजो जयति कृष्ण इत्यालपन् ययौ जयति धर्मजो जयति कृष्ण इत्यालपन् कलः स तु सुयोधनो
दुतमनः सपत्नश्रिया कलः स तु सुयोधनो दुतमनः सपत्नश्रिया मयार्पितसभामुखे स्थलजलप्रमादभ्रमीत् मयार्पितसभामुखे स्थलजलभ्रमादभ्रमीत् ततः सुमहिते त्वया क्रतुवरे निरूढे जनो ययौ जयति धर्मजो जयति कृष्ण इत्यालपन् कलः स तु सुयोधनो दुतमनः सपत्नश्रिया मयार्पितसभामुखे स्थलजलभ्रमादभ्रमीत् तदा हसितमुत्थितं द्रुपदनन्दनाभिमयोः तदा हसितमुत्थितं द्रुपदनन्दनाभिमयोः अपाङ्गकलया विभो किमपि तावदुज्जृम्भयन् अपाङ्गकलया विभो किमपि तावदुज्जृम्भयन् धराभरनिराकृतौ सपदि नाम बीजं वपन् धराभरनिराकृतौ सपदि नाम बीजं वपन् जनार्दनमरुत्पुरी निलय पाहि मामामयात् जनार्दनमरुत्पुरी निलय पाहि मामामयात् तदा हसितमुत्थितं द्रुपदनन्दनाभिमयोः अपाङ्गकलया विभो किमपि तावदुज्जृम्भयन् धराभरनिराकृतौ सपदि नाम बीजं वपन् जनार्दनमरुत्पुरी निलय पाहि माम् आमयात्। श्रीहरये नमः।